गातुं विज्ञाया गातुं विज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिं मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः सहस्रशीर्षा पुरुषः सहस्राक्षसहस्रपात् स भूमिं विस्ततो भृत्वा अत्यतिष्ठत् दशाङ्गुलम् पुरुष एवेदकं सर्वं यद्भूतं यच्चभव्यम् उतावृतत्वस्येशानः यदन्नेनातिरोहति एतावानश्च महिमा अतो ज्यायागुश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यावृतं दिवि त्रिपादोऽर्थ उदैः पुरुषः पादोऽस्येहाभवात् पुनः ततो विश्वं व्यक्रामतु साशनादशने अभि तस्मात् विराडजायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः यत्पुरुषेण हविषा देवाशिज्ञमतन्वत वसन्तो अस्यासीदाज्यम् ग्रीष्म इद्भष्टरद्धविः सप्तास्यासं परिधयः त्रिसप्तसमिषः कृताः देवाय यज्ञं तं भाताः अबध्नन् पुरुषं पशुं तं यज्ञं बर्हिः प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अजरन्त साध्या ऋषयश्च ये तस्माज्जिज्ञाः सर्वहुतः संभृतं वृषदाज्यं पशुगुस्तागुश्चक्रेवायुव्यान् आरण्यान् ग्राम्याश्च ये तस्माज्जिज्ञाः सर्वहुतः अतिस्तामानिजिज्ञिरे छन्दागुंसिजिज्ञिरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषं व्यदधुः कतिधा व्यकल्पयन् मुखं किमस्य कौ बाहू का भूरूपादामुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहूराधिन्यः कृतः ऊरूतदस्य तद्वैश्यः पद्भ्यागुंशूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत सुखाचन्द्रश्चाग्निश्च प्राणाद्वाजुरजायत नाभ्या आसीदन्तरिक्षम् शीर्ष्णाद्यौ समवर्तत पद्भ्याम्भो मृत्युशस्त्रोत्रात् तथा लोकाकम् अकल्पयन् वेदाहमेतम् पुरुषम् महान्तम् आदित्यवह्नन्तमसस्तु पारे सर्वाणि रूपाणि विचित्यधीरः नामानि कृत्वाभिवधनु यदास्ते धाता पुरस्तात्यमुदाजहार शक्रः प्रविद्वान् प्रतिशश्चतस्रः तमेवं विद्वानमृत इह भवति नान्यः पन्था अजराय विद्यते यज्ञेन यज्ञमहिरं तदेवाः तानि धर्माणि पृथवान्यासम् ते हनाकं महिमानश्चरन्ते यत्र पूर्वे साध्यास्तन्ति देवाः अध्यस्तम्भूतः पृथिवीरसात्य विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विदधद्रूपम्।